श्रीमान् वेङ्कटनाथार्य कवितार्किकेसरी वेदान्ताचार्यवर्यो मे निधत्तां सदा हृदि ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे. Two times. First verse. Yatira Saptati. कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं Whole line. Kamapyadyam gurum vande kamalagrihamedhinam. कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं. Second verse. सहधर्मचरीं शौरेः सम्मन्त्रित जगद्धितां सगधर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् सहधर्मचरीं शौरेः सम्मन्त्रितजगद्धितां सहधर्मचरीं जगद्धिताम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् अनुग्रहमयीं वन्दे नित्यमज्ञातनिग्रहाम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम् वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखं वन्दे वैकुण्ठसेनान्यं देवं सूत्रवती सखम् यद्वेत्र शिखरस्पन्दे विश्वमेतत्
विश्वमेतत् विश्वमेतत् व्यवस्थितं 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 यद्वेत्र शिखरस्पन्दे विश्वमेतत् व्यवस्थितम् यद्वेत्र शिखरस्पन्दे विश्वमेतत् व्यवस्थितं यद्वेत्र शिखरस्पन्दे विश्वमेतत् व्यवस्थितम् यस्य सारस्वतं यस्य सारस्वतं यस्य सारस्वतं स्रोतो वकुलामोद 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 वासितं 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 यस्य सारस्वतं स्रोतो वकुलामोदवासितम् यस्य सारस्वतं श्रोतो वकुलामोदवासितं यस्य सारस्वतं स्रोतो वकुलामोदवासितम् श्रुतीनां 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 विश्रमाजालं विश्रमायालं विश्रमायालं शठारिं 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 तामुपास्महे तमुपास्महे तमुपास्महे यस्य सारस्वतं स्रोतो वकुलामोदवासितम् यस्य सारस्वतं स्रोतो वकुलामोदवासितं यस्य सारस्वतं स्रोतो वकुलामोदवासितम् श्रुतीनां विश्रमाजालं शठारिं तमुपास्महे श्रुतीनां विश्रमायालं शठारिं तमुपास्महे श्रुतीनां विश्रमायालं शठारिं तमुपास्महे नाथेन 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 मुनिना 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 तेन भवेयम् तेन भवेयं तेन भवेयम् नाथवानहम् नाथवानहं नाथवानहम् Here you should be careful. Generally people tend to say Nathavahanam. It's not Vahanam. Vana. Nathavan aham. Yes, yeah. So whole verse. Nathena munina tena bhaveyam Nathavanaham. नाथेन मुनिनाथेन भवेयं नाथवानहं नाथेन मुनिनाथेन भवेयं नाथवानहम् यस्य नैगमिकं नैगमिकं यस्य तत्त्वं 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 हस्तामलकतां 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 गतं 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 यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् यस्य नैगमिकं तत्त्वं हस्तामलकतां गतं यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम् For a change, Divya, repeat from first to 5, 1 to 5, so that others also will try to okay, Mama. chant with you. 1 to 5. Can you just try? Okay, can Mama. you try? Yes, Mama. Others please follow Divya. Yeah, please. कमप्याद्यं
कमप्याद्यं गुरुं वन्दे कमलागृहमेधिनं प्रवक्ता छन्दसां वक्ता पञ्चरात्रस्य यस्वयं सह धर्मचरीं शौरेः सम्मन्त्रितजगद्धिताम् अनुग्रहमयीं वन्दे नित्यमज्ञात सेनान्यम् देवं यद्वेत्र शिखरस्पन्दे विश्वमेतद्व्यवस्थितम् यस्य सारस्वतं स्रोतो वकुलामोदवासितं श्रुतीनां विश्रमायालं शठारिं तमुपास्महे नाथेन मुनिनाथेन भवेयं नाथवानहं यस्य नैगमिकं तत्त्वं हस्तामलकतां गतम्. Very good. 6th verse. नमस्याम्यरविन्दाक्षं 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 नाथ भावे नाथ भावे नाथ भावे व्यवस्थितं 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 शुद्धसत्त्वमयं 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 शौरेः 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 अवतारमिव परम् अवतारमि नमस्याम्यरविन्दाक्षं नाथ भावे व्यवस्थितम् नमस्याम्यरविन्दाक्षं नाथ भावे व्यवस्थितं नमस्याम्यरविन्दाक्षं नाथ भावे व्यवस्थितम् शुद्धसत्त्वमयं शौरेः अवतारमिव परम् शुद्धसत्त्वमयं शौरेः अवतारमिव परम् शुद्धसत्त्वमयं शौरेः अवतारमिव परम् अनुज्झितक्षमायोगम् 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 अपुण्यजनबाधकम् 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 अनुज्झितक्षमायोगम् अपुण्यजनबाधकम् अनुज्झितक्षमायोगम् अपुण्यजनबायोगम् अस्पृष्टमदरागं तम् अस्पृष्टमदरागं तम् अस्पृष्टमदरागं तम् रामं तुर्यम् रामं तुर्यं रामं तुर्यम् उपास्महे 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 अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे विगाहे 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 यामुनं तीर्थं यामुनं तीर्थं यामुनं तीर्थं साधु बृन्दावने साधु बृन्दावने साधु बृन्दावने स्थितं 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 निरस्त
जिह्मगस्पर्शे स्पर्शे जिह्मगस्पर्शे यत्र कृष्णः यत्र कृष्णः यत्र कृष्णः कृतादरः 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 विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितम् विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितम् विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितम् निरस्तजिह्मगस्पर्शे यत्र कृष्णः कृतादरः निरस्तजिह्मगस्पर्शे यत्र कृष्णः कृतादरः निरस्तजिह्मगस्पर्शे यत्र कृष्णः कृतादरः दयानिघ्नं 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 यतीन्द्रस्य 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 दयानिघ्नं यतीन्द्रस्य निघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये देशिकं पूर्णमाश्रये देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो येन विश्वसृजो येन विश्वसृजो विष्णोः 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 अपूर्यथ अपूर्यत अपूर्यत मनोरथः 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 येन विश्वसृजो विष्णोः अपूर्यत मनोरथः येन विश्वसृजो विष्णोः सृजो प्रणामं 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 लक्ष्मणमुनिः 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 प्रतिगृह्णातु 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 मामकं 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 प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकम् प्रसादयति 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 यत्सूक्तिः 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 स्वाधीन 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 पतिकां श्रुतिम् पतिकां श्रुतिं पतिकां श्रुतिं प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् सूक्तिः स्वाधीनपतिकां श्रुतिं प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम् So Divya, chant from 6th to 10th. Try to chant. Okay, Mama. Yes, Namasyami. नमस्याम्यरविन्दाक्षं नाथ भावे व्यवस्थितम्
स्थितं शुद्धसत्त्वमयं शौरेः अवतारमिवापरम् अनुद्धितक्षमायोगम् अपुण्यजनबाधकम् अस्पृष्टमदरागं तं रामं तुर्यमुपास्महे विगाहेयामुनं तीर्थं साधु बृन्दावने स्थितं निरस्तजिह्मगस्पर्शे यत्र कृष्णकृतादरः दयानिघ्नं यतीन्द्रस्य देशिकं पूर्णमाश्रये येन विश्वसृजो विष्णोः अपूर्यतमनोरथः प्रणामं लक्ष्मणमुनिः प्रतिगृह्णातु मामकं प्रसादयति यत्सूक्तिः स्वाधीनपतिकां श्रुतिम्. वेरी गुड. कवितार्किकसिंहाय कल्याणगुणसालिने श्रीमते वेंकटेशाय वेदांतगुरवे नमः. Organizers, any announcement?